प्रजां सूरीरिषं देवाग्ने विश्वम्भराः आत्वाहुं संवृष्ट्या भवेतस्य हिरण्यवर्णां हरिणिमासदेशि सम्प्रजा प्रयोजनमानाय लोकं ऊर्जं पुष्टिं ददत्या वृत्वा अनुष्ठेनात्मेकमित्या ब्रह्मणोऽपि नागसंरूपस्य नमश्चक्राय महाज्वालाय महादीप्तरूपाय सर्ववर्णां महातेजानाम् अभयङ्करस्य ईशान्यां देहीं ब्रह्माण्यां स्वदीप्तताः पापान्धां सर्वाक्षयमाणार्भकस्यात्मे देवागुं मित्रावरुणं धेयन्नो अस्तु मे विद्वाक्ष्यमाणस्य विद्वान् तद्रूपं विराटमानः आत्वागुं संवृष्टया भवेत् तस्या नामो निहिता गुहाणः जग्नेव कृत्निर्विचावनानावों श्रीराण्यै नमः ॐ रमायै नमः ॐ ओंकाररूपिण्यै नमः ॐ सदनायै नमः ॐ शक्तियै नमः ॐ आदिरूपिण्यै नमः ॐ मूकाम्बिकायै नमः ॐ सर्वमङ्गलायै नमः ॐ विजितेन्द्रियायै नमः ॐ संहारणमूर्तये नमः ॐ देवी सर्वरुद्रिणी भयङ्करी सर्वसौभाग्यदायिनी महाबलां तेजसां जुहोमित्वां परिद्वाग्ने समिधक्षतस्याः विश्वचक्षणां विश्वभूतिदायिनीं सर्वामरोगतां तीक्ष्णानां भयङ्करस्य सर्वां भयक्रोधानाम् अमृतोद्भवस्य सर्वां चक्षुषां बृहदाभाः वैष्णवीं भगवती